नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम क्त प्रत्यंतों के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में उसी विषय पर और अधिक जानकारी प्राप्त करेंगे। नमो नमः। सर्वेभ्यः स्वागतम्। पूर्वतन कक्षायां वयं क्त प्रत्ययान्तानां पाठनम् आरब्धवन्तः आस्म। अस्यामपि कक्षायां तस्य एव विषयस्य अनुवर्तनं कुर्मः। भवन्तः जानन्ति एव यत् क्त प्रत्ययस्य प्रयोगः भूतकाले भवति इति। कस्मिन् काले भवति? भूतकाले भवति। रूपाणि च कथं भवन्ति? गतं, पठितं, नीतं, लिखितं, उक्तं, दृष्टं, श्रुतं इत्यादि प्रकारेण रूपाणि भवन्ति इति वयं ज्ञातवन्तः। सः प्रयोगः कर्मणि प्रयोगः इत्यतः कर्तुः तृतीया विभक्तिः भवति इत्यपि वयं ज्ञातवन्तः। अतः एव वाक्यकथन समये रामेण अरण्यं गतं, गोविंदेन पुस्तकं पठितं, तेन धनं नीतम् एवं प्रकारेण वाक्यानि भवन्ति। कर्तुः तृतीया विभक्तिः भवति इति एकः विषयः। अपरोपि विषयः अस्ति। क्त प्रत्ययान्तं रूपं यदस्ति तद् विशेषणं भवति। यदा तद् विशेषणं भवति तदा विशेषण विशेष्ययोः प्रयोगे यः सामान्यः नियमः अस्ति सः नियमः अन्वितः भवति। विशेषण विशेष्ययोः प्रयोगे सामान्य नियमं वयं जानीमः यत् विशेष्यस्य यत् लिंगं, या विभक्तिः, यत् वचनं भवति तदेव लिंगं, सा एव विभक्तिः, तच्च वचनं विशेषणस्यापि भवति इति। तमेव विषयं स्वीकृत्य अद्यतनं पाठम् अनुवर्तयामः। आदौ अहं त्रीणि वाक्यानि लिखामि। भवतः नाम किम्? मम नाम अनिलः। अनिलः, समीचीनम्। अनिलेन पाठः पठितः। अनिलेन कविता पठिता। अनिलेन पद्यं पठितम्। एकत्र पठितः, अन्यत्र पठिता, अपरत्र पठितम् इति प्रयोगः कृतः अस्ति। यतः अनयोः विशेषण विशेष्य भावः अस्ति। इदानीं वयम् एतादृशमेव अभ्यासं कुर्मः। सः अभ्यासः एवं भवति। अद्य भवद्भिः सर्वैः
बहूनि कार्याणि कृतानि स्युः केन केन किं किं कार्यं कृतम् इति वक्तव्यं साहाय्यार्थम् अहमत्र शब्दद्वयं लिखामि मया कृत एतावदेव अहं लिखामि भवत्सु एकैकेनापि मया कार्यं कृतं मया स्नानं कृतं मया पूजा कृता मया अभ्यासः कृतः अनेन क्रमेण वाक्यानि वक्तव्यानि वदन्ति वा अस्तु वदामः भवान् आरम्भं करोतु मया जलक्रीडा कृता मया गृहकार्यं कृतम् मया निद्रा कृता मया गीताभ्यासः कृतः मया व्यायामः कृतः मया ध्यानं कृतम् मया भोजनं कृतम् मया स्वच्छता कृता मया अलङ्कारः कृतः मया जलपानं कृतम् मया धनसङ्ग्रहः कृतः समीचीनम् इदानीम् अस्मिन् स्थाने अन्यत् शब्दद्वयं लिखामि भवतः नाम किं मम नाम सुनीलः सुनीलः सुनीलेन दृष्ट सुनीलेन नगरं दृष्टं सुनीलेन काशी दृष्टा एतेन प्रकारेण बहूनि वाक्यानि वयं वक्तुं शक्नुमः भवन्तः सर्वे वदन्तु इदानीं सुनीलेन किं किं दृष्टं भवती आरम्भं करोतु सुनीलेन सागरः दृष्टः समीचीनं सुनीलेन मृगालयः दृष्टः सुनीलेन नरकः दृष्टः नरकः दृष्टः बहु समीचीनं भवान् वदतु सुनीलेन सूर्यः दृष्टः सुनीलेन चन्द्रग्रहणं दृष्टः चन्द्रग्रहणं दृष्टं पुनः वदतु सुनीलेन चन्द्रग्रहणं दृष्टम् सुनीलेन प्रतिबिम्बः दृष्टः सुनीलेन सर्पः दृष्टः सुनीलेन चित्रं दृष्टम् सुनीलेन शिशुः दृष्टः सुनीलेन अरण्यं दृष्टम् समीचीनं सुनीलेन बहु बहु दृष्टम् अस्ति भवतु अन्यम् अभ्यासं कुर्मः भवत्याः नाम किं मम नाम निखिला निखिला निखिलया बहूनि वस्तूनि आनीतानि निखिलया कानि कानि आनीतानि इति इदानीं भवन्तः वदन्तु यथा पूर्वं शब्दद्वयम् अहं लिखामि वदन्ति वा भवान् आरम्भं करोतु निखिलया पादकन्दुकः आनीतः निखिलया जङ्गमदूरवाणी आनीता निखिलया कर्णकुण्डलम् आनीतम् निखिलया कण्ठहारम् आनीतम् निखिलया कण्ठहारः आनीतः पुनः वदतु निखिलया कण्ठहारः आनीतः निखिलया फलम् आनीतम्
निखिलया दन्तकूर्चः आनीतः निखिलया द्विचक्रिका आनीता निखिलया अग्निपेटिका आनीता निखिलया नूतनवस्त्रम् आनीतम् निखिलया गणकयन्त्रम् आनीतम् समीचीनं निखिलया तर्हि बहूनि वस्तूनि आनीतानि सन्ति। अभी तक आपने क्त प्रत्यांत के बारे में विभिन्न अभ्यासक्रम देखा है और यह स्पष्ट हो गया होगा कि क्त प्रत्यांत शब्द कर्म पद के लिंग का अनुसरण करता है। भवतु अग्रिमम् अभ्यासं कुर्मः। अधुना अहं शब्दद्वयं वदामि, मध्ये कर्मपदमपि अहमेव वदामि, तदनुसारं क्तप्रत्ययान्तरूपं परिवर्त्य भवन्तः वाक्यं वदेयुः। यथा कविना लिखित काव्यं वदामि चेत् कविना काव्यं लिखितम् इति वक्तव्यं। वदन्तु काव्यं कविना काव्यं लिखितं पद्यं कविना पद्यं लिखितं श्लोकः कविना श्लोकः लिखितः कविता कविना कविता लिखिता उपन्यासः कविना उपन्यासः लिखितः टुप्कथा कविना तुक्कथा लिखिता लेखः कविना लेखः लिखितः चित्रं कविना चित्रं लिखितम् कविः चित्रं न लिखति, कविना चित्रं न लिखितं। भवतु वाक्यं समीचीनम्। इदानीं लतया दत्तम् इति वाक्यं कर्मपदं परिवर्तयामि, वाक्यानि वदन्तु। फेनकं लतया फेनकं दत्तं पुस्तकं लतया पुस्तकं दत्तं लेखनी लतया लेखनी दत्ता कंठहारः लतया कण्ठहारः दत्तः मिष्टान्नं लतया मिष्टान्नं दत्तं पेयं लतया पेयं दत्तं सञ्चिका लतया सञ्चिका दत्ता विशेषण विशेष्य संबंधे सामान्य नियमानुसारं विशेषण विशेष्ययोः लिंगं समानं भवति इत्यस्य अभ्यासम् एतावत् पर्यन्तं वयं कृतवन्तः। तत्र अन्यः अंशः अस्ति, विशेषण विशेष्ययोः वचनम् अपि समानं भवति इति। यथा वाक्यद्वयं पश्यामः। कविना श्लोकः लिखितः, एतत्तु भवन्तः जानन्ति एव। अग्रे कविना श्लोकौ लिखितौ, कविना श्लोकाः लिखिताः। अत्र श्लोकौ इति द्विवचनम् अस्ति, अतः अत्रापि लिखितौ इति द्विवचनप्रयोगः कृतः अस्ति। अत्र कविना श्लोकाः इति बहुवचनं प्रयुक्तमस्ति, अतः अत्रापि लिखिताः इति बहुवचनप्रयोगः कृतः अस्ति। आरम्भे द्विवचनस्य अभ्यासं कुर्मः। अहं तादृशं वाक्यं वदामि यत्र कर्मपदम् एकवचनान्तं भवति। भवन्तः द्विवचने परिवर्तनं कृत्वा वाक्यं वदन्तु। यथा तेन ग्रन्थः पठितः,
भवन्तः वदन्ति तेन ग्रन्थौ पठितौ। ज्ञातं वा? वदन्तु। तेन ग्रन्थः पठितः। तेन ग्रन्थौ पठितौ। बालकेन अभ्यासः कृतः। बालकेन अभ्यासौ कृतौ। मात्रा दन्तकूर्चः आनीतः। मात्रा दन्तकूर्चौ आनीतौ। भगिन्या कण्ठहारः आनीतः। भगिन्या कण्ठहारौ आनीतौ। अनुजेन कन्दुकः आनीतः। अनुजेन कन्दुकौ आनीतौ। मया सञ्चिका आनीता। अत्र तु सञ्चिका इति स्त्रीलिङ्गशब्दः अस्ति, अतः द्विवचने सञ्चिके इति वक्तव्यं। मया सञ्चिके आनीते। वदन्तु। मया सञ्चिके आनीते। मया स्थालिका आनीता। मया स्थालिके आनीते। मया घटी आनीता। मया कट्यौ आनीते। समीचीनं। नपुंसकलिङ्गेपि एवमेव परिवर्तनं भवति। मया फलम् आनीतं। मया फले आनीते। वदन्ति वा? अग्रे वदन्तु। मया गृहं क्रीतं। मया गृहे क्रीते। मया मन्दिरं दृष्टं। मया मन्दिरे दृष्टे। मन्दिरे दृष्टे। पुनः वदन्तु। मया मन्दिरे दृष्टे। एवं द्विवचनस्य प्रयोगः भवति। बहुवचनप्रयोगे तु यथा कविना श्लोकाः लिखिताः। मया कार्याणि कृतानि। मया कविताः वाचिताः। एतेन प्रकारेण बहुवचनरूपाणामपि प्रयोगः भवति। क्त प्रत्यांत शब्द कर्म पद के वचन का भी अनुसरण करता है, यह भी आपने देखा है। सर्वत्र सम्पदस्तस्य सर्वत्र सम्पदस्तस्य सन्तुष्टं यस्य मानसम् उपानद्गूढपादस्य ननु चर्मावृतैव भूः ननु चर्मावृतैव भूः सर्वत्र सम्पदस्तस्य सन्तुष्टं यस्य मानसम् उपानद्गूढपादस्य ननु चर्मावृतैव भूः ननु चर्मावृतैव भूः। यस्य मानसम् असन्तुष्टम् अस्ति सः सर्वत्र अभावमेव पश्यति। तद्विपरीतरूपेण यस्य मानसं सन्तुष्टम् अस्ति सः सर्वत्र सुखमेव पश्यति। तस्य दृष्ट्या सर्वमपि जगत् सुखमयमेव भवति। अत्र सुभाषितकारः काञ्चित् उपमां दर्शयति। यस्य पादौ चर्मणा नाम चर्मनिर्मितपादरक्षया आवृतौ भवतः
तस्य सर्वमपि जगत् चर्मावृतम् इव संतोषदायकमेव भवति। सुभाषित का अर्थ, जिसका मन संतुष्ट है उसके लिए सारी दिशाएं सुखदायक ही होती हैं। ठीक उसी तरह से जैसे जो चर्म निर्मित पादरक्षा पहनता है उसको सारी धरती चर्म से आवृत जैसी सुखदायक प्रतीत होती है। पूर्वं कुरुक्षेत्रे मलयप्रभः नाम कश्चन महाराजः आसीत्। सः अत्यन्तं धार्मिकः सज्जनः। कदाचित् तस्य राज्ये दुर्भिक्षः जातः, प्रजानां कष्टं सञ्जातं। तदा महाराजः प्रजाभ्यः धनधान्यादिकं वितरयितुम् उद्युक्तः अभवत्। परन्तु दुष्टाः केचन मन्त्रिणः तथा न करोतु इति महाराजं निवेदितवन्तः। महाराजोपि तेषां वचनं श्रुत्वा वितरणकार्यात् विरतः अभवत्। तदा महाराजस्य पुत्रः राजकुमारः इन्दुप्रभः पितरं निवेदितवान्, ताता किमर्थं वितरणं न करोति इति। तदा महाराजः उक्तवान्, नाहं कल्पवृक्षः, यदि अहं कल्पवृक्षः स्यां तर्हि सर्वेभ्यः सर्वम् अदास्यम् इति। पितुः वचनं श्रुतवतः इन्दुप्रभस्य मनसि विचारः आगतः, मया कल्पवृक्षेण भवितव्यम् इति। सः तदर्थं नगरं परित्यज्य तपोवनं गतवान्, घोरं तपः आचरितवान्। इन्दुप्रभस्य तपसा इन्द्रः सन्तुष्टः अभवत्, सः प्रत्यक्षः अभवत्। इन्द्रस्य प्रभावकारणात् झटिति दुर्भिक्षः अपगतः अभवत्। इन्दुप्रभः कल्पवृक्षरूपेण तस्मिन्नेव राज्ये स्थितः अभवत्। अधुना सः कल्पवृक्षः कंपमानाभिः शाखाभिः सर्वान् समीपम् आह्वयति इव आसीत्। जनाः सर्वे कल्पवृक्षस्य समीपम् आगच्छन्ति, यद्यदपेक्षितं सर्वं प्रार्थयन्ते, प्राप्नुवन्ति च। एवमेव कश्चन कालः गतः। कदाचित् इन्द्रः तत्र आगतवान्। कल्पवृक्षरूपिणम् इन्दुप्रभम् उक्तवान्, राजकुमार, अधुना भवतः अपेक्षा पूर्णा अस्ति, जनानां मनोरथाः अपि पूर्णाः सन्ति, अतः किमर्थम् अत्र तिष्ठति? भवान् स्वर्गलोकम् आगच्छतु इति। किन्तु राजकुमारः वदति, स्वर्गलोके बहवः कल्पवृक्षाः सन्ति, किन्तु भूलोके कल्पवृक्षाः न सन्ति, अतः अहम् अत्रैव तिष्ठामि, जनानां सेवां करोमि इति। इन्द्रः उक्तवान्, यदि प्रजानां सेवा करणीया इति दृष्ट्या भवान् अत्र तिष्ठति तर्हि सर्वाः प्रजाः स्वीकृत्य एव भवान् स्वर्गलोकम् आगच्छतु इति। तदानीमपि राजकुमारः वदति, यद्येवं भवान् सर्वाः प्रजाः स्वर्गलोकं नयतु, अहं तु अग्रेपि अत्रैव स्थास्यामि इति उक्तवान्। देवेन्द्रोऽपि तस्य परोपकार बुद्ध्या अत्यन्तं विस्मितः जातः। कथायाः अर्थं ज्ञातवन्तः किल? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। इसी के साथ